वेङ्कटपतेर्विष्णोः परां प्रेयसी तद्वक्षस्थलनित्यवासरसिकां तत्क्षान्तिसंवर्धिनीं पद्मालङ्कृतपाणिपल्लवयुगां पद्मासनस्थां श्रियम्
గమ సగ ని స దని స దని స దని స స స మా మ మ మ మ మ ని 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 స ని ద ని ద మ ద మ గ స గ మ ద ని స అమరాంగనలదే ఆడేరు ప్రమదంబుననదే పాడేరు అమరాంగనలదే ఆడేరు ఇలధరుడదివో ఇంద్రరథముపై కెలయుచు దిక్కులు గెలిచిని ఇలధరుడదివో ఇంద్రరథముపై కెలయుచు దిక్కులు గెలిచిని బాలశేషాదులు బ్రహ్మ శివాదులు బాలశేషాదులు బ్రహ్మ శివాదులు చెలగి సేవలటు చేసేరు అమరాంగనలదే ఆడేరు ప్రమదంబుననదే పాడేరు అమరాంగనలదే ఆడేరు అలమేల్ మంగతో అటు శ్రీ వెంకట నిలయుడ రథమున నెగడీని అలమేల్ మంగతో అటు శ్రీ వెంకట నిలయుడ రథమున నెగడీని నలగడ ముక్తులు నారదాదులను పొలప మిగులగడు పొగడేరు గమదని స ని సదా ని సదని మద గమ సగ ని సదని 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 స స స మా మ మ మ మ మ ని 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 స ని ద ని ద మ ద మ గ స గ మ ద ని స అమరాంగనలదే ఆడేరు ప్రమదంబుననదే పాడేరు అమరాంగనలదే ఆడేరు ప్రమదంబుననదే పాడేరు అమరాంగనలదే
చేత తీగె సంసార మత్తులు తెలియక వీరివలె వేగినంతానయ్యేమంటే విరవుల బడువు తీగె సంసార మత్తులు తెలియక వీరివలె వేగినంతానయ్యేమంటే విరవుల బడువు
विद्याञ्जयस्तद्वेदो भयग्रसः विद्यया मृत्युञ्जे त्वा विद्ययामृतमश्नुते अन्धन्दमप्रवेशन्ते ये सम्भोजमुपासते ततो भूयायपते तमो यौ सम्भोत्याग्ररताः अन्यदेवा उत्सम्भवादन्यदाहुरसम्भवात् इति श्रोमधेरानाञ्जेन तद्वेददक्षिरे सम्भोदञ्च विनाशञ्जयस्तद्वेदोपयग्रसः नाथेरामृत्युन्ते त्वा सम्भोत्यामृतमश्नुते हिरण्मयेन पात्रेण सत्यस्यापेहितं मुखम् तत्त्वं पोषण्णपवृण सत्यधर्माय धृष्टये पोषण्णकर्णयमसौर्यप्राजापत्यव्यो हरस्मे समोहते जोयत्ते रूपं कल्याणतमं तत्ते पश्यामि योऽश्रवसो पुरुषः सोऽहमस्मि वायुरनिलममृतमते तं पद्मान्तग्रशरीरम् ॐ क्रतो स्मर कृतज्ञस्मर क्रतो स्मर कृतज्ञस्मर अग्नेनय सुपदाराय अस्मान् विश्वानि देववयुनानि विद्वान् याज्ञस्पञ्जोहराणमेनो भूयट्टान्ते नमावग्यं विधेमा ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्तिः देवोत्तमे देवता सार्वभौमे श्रीमदखिलाण्डकोटि ब्रह्माण्डनायके भगवन्नारायणाभिमतारूपस्वरूपरूपगुणधूमेश्वर्य शीलाज्जनपतिगा सङ्ख्येय कल्याणगुणगणे पद्मबलालये भगवती श्रियन्देवी पद्मावती देवी कृष्णयजुर्वेद प्रिये कृष्णयजुर्वेद मम धारय ॐ समुद्र उदरमन्तरिक्षं वायुर्द्यावः पृथिवी आण्डौ ग्रावासे भस्वो मोदेतो गच्छञ्जिभ्यत् तद्विद्योदधे यद्विधूनते तत्स्तनगति यन्मेहति तद्वर्ष वागे वास्य वागहर्वा अश्वस्य जायमा महिमा पुरस्ताज्जायते रात्रिरेणं महिमा पश्चादनुजागत एतौ महिमानावस्त्वमभितः सम्बभूवतुर्हयो देवानः ददर्वासुरान् वाजी गन्धर्वानस्व मनुष्याः समुद्रो वा अश्वस्य योनिः समुद्रो बन्धुः यद्दर्शपूर्णमासौ गजते अश्वस्य एतदनुकृतिः स्म वै पुरा अश्वस्य मेध्यस्य पदे पदे जुह्वति यो वा अश्वस्य मेध्यस्य विवर्तनं वेद अश्वस्यैव मेध्यस्य विवर्तने जुहोति असौ वा आदित्यो स्वः स आहवनीयमागच्छति तद्विवर्तते यदग्निहोत्रं जुहोति अश्वस्यैव मेध्यस्य विवर्तने जुहोति एतदनुकृतिः स्म वै पुरा
अश्वस्य मेध्यश्च विवर्तने जुह्वति यदेकादशेहन् प्रभृज्यते इन्द्रो भूत्वा तृष्टुभमेति यद्वादशेहन् प्रभृज्यते सोमो भूत्वा सुत्यामेति यत्पुरस्तादुपसदान् प्रभृज्यते तस्मादितः परागमोल्लोकागस्तपन्नेति यदुपरिष्टादुपसदान् प्रभृज्यते तस्मादमुतोर्वागिमाल्लोकागस्तपन्नेति य एवं वेद ऐवतपति तस्यैवात्मा पदवित्तं विदित्वा न कर्मणा लिप्यते पापकेन पञ्चपञ्चाशतस्त्रिवृतः संवत्सराः पञ्चपञ्चाशतः पञ्चदशाः पञ्चपञ्चाशतः सप्तदशाः पञ्चपञ्चाशत एकविंशाः विश्वसृजाको सहस्रसंवत्सरम् एतेन वै विश्वसृजकिदं विश्वमसृजन्त यद्विश्वमसृजन्त तस्माद् विश्वसृजः विश्वमेनाननु प्रजायते ब्रह्मणः सायुज्यकोशलोकतायन्ति एतासामेव देवतानागो सायुज्यम् साष्टिताकोशमानलोकतायन्ति य एतदुपगन्ति ये चैनत्प्राहुः येभ्यश्चैनत्प्राहुः ॐ तस्यैवं विदुषो यज्ञस्याहत्पाकजमानः श्रद्धापत्नी शरीरमिद्भवनो वेद लोकवानि वेदशिखाहृदययोपकामः जम्मण्य पशुस्तपोग्निः समगिता दक्षिणा वा भूता प्राणवुत्काता चक्षुरध्वर्युर्मनो ब्रह्म श्रोत्रमग्निर्यावद्धिगते साधि क्षागतस्तादिगत्पिबति तदस्य सोमपानं यद्रमते तदुपसतो यत्सञ्चरत्युपविश सप्रवर्ग्यो यन्मुखं ददाह वरीयो यदस्य विज्ञानं तद्युहोति यत्सायं प्रातरत्युत यत्सायं प्रातर्मध्यन्दिनं च तानि सवनानि ये अहोरात्रे ते दर्शपूर्णमासौ ये अर्धमासाश्च मासाश्च ते चातुर्मास्यानि ये ऋतवस्ते पशुमन्ता ये संवत्सराश्च परिवत्सराश्च ते हर्षणा सर्ववेदसंवा एतत्सत्रं यन्मरणं तदववृथ एतद्वैतरावर्यमग्निहोत्रकं सत्रं यदेवं विद्वानुदगयते प्रवीगते देवानामेव महिमानं गत्वादित्यस्य सायुज्यं गच्छत्यथयो दक्षिणे प्रवीगते पितॄणामेव महिमानं गत्वा चन्द्रमसः सायुज्यं गच्छत्येतो सूर्या चन्द्रमसोर्महिमानो ब्राह्मणो तस्मात् ब्रह्मणो महिमानमाप्नोति तस्मात् ब्रह्मणो महिमानमेत्युपनिषत् देवदेवोत्तमे देवता सर्वभूमे श्रीमदखिलाण्डकोटि ब्रह्माण्ड नायिके सामवेद प्रिये सामवेद मम धारया उन्नायामि होय उन्नायामि होय उन्नायामि होय आदित्यं प्रासयन्तावन्नायामि होय आदित्यं प्रासयन्तावन्नायामि होय आदित्यं प्रासयन्तावन्नायामि होय अहोरात्राञ्जरित्राणि होय अहोरात्राञ्जरित्राणि होय अहोरात्राणि
तस्यामसावादित्य ईयते हाव तस्यामसावादित्य ईयते हाव तस्यामसावादित्य ईयते हाव तस्मिन् वयमीयमान ईयामहे हाव तस्मिन् ईयामहे हाव तस्मिन् वयमीयमान ईयामहे हाव ईयामहे हाव ईयामहे हाव ईयामहे हाव प्रियेदा मंदिराक्षरे प्रियेदा मंदिराक्षरे प्रियेदा मंदिराक्षरे प्रजापतयो वाच प्रजापतिर्मनवे मन प्रजाभ्यः आचार्य कर्मादिशेषेण नाभिमावृत्त्यनपि संवदेशे स्वाध्याय धार्मयान् विदधत आत्मनि सर्वेन्द्रियाणि सम्प्रतिष्ठाप्य अहिंसं सर्वभूतान्यन्यत्र त्रेत्येभ्यः सकल्वेनं वर्तयन्यावदायुषं वर्तते न च पुनरावर्तते तममाङ्गानि प्राणचक्षुश्रोत्रमदो बलमिन्द्रियाणि च सर्वाणि सर्वं ब्रह्मोपनिषदं माहं ब्रह्म निराकुर्या मामा ब्रह्म निराकरोतु निराकरणमस्तु निराकरणं मे अस्तु तदात्मनो ते मयि सन्तु ओम शांति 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 देवता सार्वभौम श्रीमदुखिलाण्डकोटि ब्रह्माण्ड नायिके समस्त जननी पद्मावती देवी अथर्ववेद प्रिये अथर्ववेद मम धारय ओम शान्ताद्यो शान्ता पृथिवी शान्तमिदमुर्वा अन्तरिक्षं शान्ता ओदन्वतीरापश्शान्ता नः सन्तोषाधीः शान्तानि पूर्वरूपाणि शान्तन्नो अस्ति कृताकृतं शान्तं भूतं च भव्यं च सर्वमेव समस्तु नः इयं या पारमेष्ठिनी वाग्देवी ब्रह्मा संसिता यैव सा सृजे घोरं तयैव शान्तिरस्तु नः इदं यत्पारमेष्ठिनं मनो वां ब्रह्मा संसितं येनैव सा सृजे घोरं तेनैव शान्तिरस्तु नः इमानि यानि पञ्चेन्द्रियाणि मनःषष्ठानि मे हृदि ब्रह्माणा संसेतानि ये रेव सा सृजे घोरं तैरेव शान्तिरस्तु नः सुतामया वरदा वेदमाता प्रचोदयन्तां पावमाने द्विजानाम् आयुः प्राणं प्रजां पसंकीर्तिं द्रवीणं ब्रह्मवर्चसं मश्चन् दत्त्वा व्राजत ब्रह्मलोकं यस्मात् कोशादुदभारामवेदं तस्मिन्नन्तरवदध्म एनं कृतमिष्टं ब्रह्माणो वीर्येण तेनामा देवास्तपसावतेह ओम प्रत्यगानन्दं ब्रह्मपुरुषं प्रणवस्वरूपम् अकार उकार मकार इति तारेणदासपदपदस्ततो विधि प्रभुत्वामुच्यते योगे जन्म संसार बन्धनात् ओम नमो नारायणायेति मन्त्रोपासकः वैकुण्ठभुवनलोकं गमिष्यति तैदं पुण्डरीकं विद्यानघनं तस्मात् तद्रावन्मात्रं ब्रह्मण्यो देवकी पुत्रो ब्रह्मण्यो मधुसूदनो सर्वैवोदत्तमेकं नारायणं कारणरूपमकार परब्रह्म येन सर्वधिरो योधीते प्रातरधीयानो रात्रिकृतं पापं नाशयति सायमधीयानो दिवसकृतं पापं नाशयति आद्यन्तेनवादित्याभिमुखो धीयानः वैकुण्ठपदगौपपादकात् प्रमुच्यते सर्ववेदपारायणं पुण्यं लभते नारायण सायुज्यमवाप्नोति नारायण सायुज्यमवाप्नोति यदेवं वेद इत्युपनिषत् आभिर्गीर्भिर्यततो नमो नमाप्यायय हरिभो वर्धमानः
यदा स्तोत्रभ्यो बहिगोत्रारुजासि भूयिष्ठभाजो अधते स्यामा ब्रह्म प्रावादित्पतन्नो माहासीत् ॐ शान्ति शान्ति शान्तिः ब्रह्मोपदेष्ट्रे मे गुरवे दैवताय च प्राप्याय प्रापकायास्तु वेङ्कटेशाय मङ्गलम्